अथ दुर्गासहस्रनामस्तोत्रम् ॐ महाविद्या जगन्माता महालक्ष्मीः शिवप्रिया विष्णुमायाशुभा शान्ता सिद्धा क्षमा क्षमाकान्तिः प्रभाज्योत्स्ना पार्वती सर्वमङ्गला हिङ्गुलाचण्डिकातन्ता पद्मालक्ष्मीर्हरिप्रिया त्रिपुरानन्दिनीनन्दा सुनन्दासुरवन्दिता यज्ञविद्या महामाया वेदमाता सुधा धृतिः प्रीतिप्रदा प्रसिद्धा च मृडानि विन्ध्यवासिनी सिद्धविद्यामहाशक्तिः पृथिवी नारदसेविता पुरोहूतप्रियाकान्ता कामिनी पद्मलोचना प्रह्लादिनी महामाता दुर्गा दुर्गतिनाशिनी ज्वालामुखी सुगोत्रा च ज्योतिः कुमुदवासिनी दुर्गमा विद्या सर्वगतिः पुरवासिनी अपर्णा शम्भरी माया मदिरा मृदुहासिनी कुलवागीश्वरी नित्या कृशोदरी कामेश्वरी च नीला च भीरुण्डावन्निवासिनी लम्बोदरी महाकाली विद्याविद्येश्वरी तथा नरेश्वरी च सत्या च सर्वसौभाग्यवर्धिनी सङ्कर्षिणी नारसिंही वैष्णवी च महोदरी कात्यायनी च चम्पा च सर्वसम्पत्तिकारिणी नारायणी महानिद्रा योगनिद्रा प्रभावती प्रज्ञापारमिता प्राज्ञा तारा मधुमती मधुः सुधाधारा कालिका सिंहवाहन ओङ्कारा च सुधाकारा चेतना कोपनाकृतिः अर्धबिन्दुधराधारा विश्वमाता कलावती पद्मावती सुवस्त्रा च प्रबुधा च सरस्वती पुण्डासना जगद्धत्री बुद्धमाता जनेश्वरी जिना माता जिनेन्द्रा च शारदा हंसवाहना राजलक्ष्मीर्वषट्कारा सुधाकारा सुधसुका राजनीतिस्त्रयी वार्ता दण्डनीतिः क्रियावती सद्भूतिस्तारिणी श्रद्धा सद्गतिः सत्यपरायणा सिन्धुर्मन्दाकिनी गङ्गा यमुना च सरस्वती गोदावरी विपाशा च कावेरी च शतहृदा सरयूश्चन्द्रभागा च कौशिकी गण्डकी शुचिः नर्मदा कर्मनाशा च चर्मण्वती च वेदिका वेत्रवती वितस्ता च वरदा नरवाहना सतीपतिव्रता साध्वी कुचक्षुः कुण्डवासिनी एकचक्षुः सहस्राक्षी शुश्रोणीर्भगमालिनी सेनाश्रोणीः पताका च सुव्यूहा युद्धकाङ्क्षिणी पताकिनी दयारम्भा विपञ्ची पञ्चमप्रिया परापरकलाकान्ता त्रिशक्तिर्मोक्षदायिनी इन्द्री माहेश्वरी ब्रह्मी कौमारी कमलासना इच्छा भगवती शक्तिः कामधेनुः कृपावती वज्रायुधा वज्रहस्ता चण्डी चण्डपराक्रमा गौरी सुवर्णवर्णा च स्थितिसंहारकारिणि एकानेका महेज्या च शतबाहुर्महाभुजा भुजङ्गभूषणाभूषा षट्चक्राक्रमवासिनी शत षट्चक्रभेदिनी श्यामा कायस्था कायवर्जिता सुस्मिता सुमुखी क्ष्यामा मूलप्रकृतिरीश्वरी अजा च बहुवर्णा च पुरुषार्थप्रवर्तिनी रक्तानीलासिता श्यामा कृष्णापीता च कर्पुरा क्षुधा तृष्णा जरा वृद्धा तरुणी करुणालया मुहूर्ता च निमिषाकालरूपिणी सुवर्णरसनानासा चक्षुः रसा गन्धप्रिया सुगन्धा च सुस्पर्शा च मनोगतिः मृगनाभिर्मृगाक्षी च कर्पूरामोदधारिणी पद्मयोनिः सुकेशी च भगरूपिणी योनिमुद्रा महामुद्रा हेचरी खगवामिनि मधुश्रीर्माधवीवल्ली मधुवत्ता मधोद्धता मातङ्गीशुकहस्ता च रक्त पुष्पपाणीक्षुचापिनि रक्ताम्बरधरा क्षीपा रक्तपुष्पावतंसिनी शुभ्राम्बरधरा धीरा महाश्वेता वसुप्रिया सुवेणीपद्महस्ता च मुक्ताहारविभूषणा कर्पूरामोदनी श्वास पद्मिनी पद्ममन्दिरा खड्गिनी खड्गिनीचक्रहस्ता च चा, परिघायुधा चापिनी पाशहस्ता च चा, त्रिशूलवरधारिणी सुबाणाशक्तिहस्ता च मयूरवरवाहना वरायुधरा वीरा वीरपानमदोत्कटा वसुधा वसुधारा च जया शाकम्भरी शिवा विजया च जयन्ती च शत्रुनाशिनी अन्तर्वती वेदशक्तिर्वरदावरधारिणि शीतला च सुशीला च बालग्रहविनाशिनी कौमारी च सुपर्णा च कामाख्या कामवन्दिता जालन्धरधरानन्ता कामरूपनिवासिनी कामबीजवती सत्या सत्यमार्गपरायणा स्थूलमार्गस्थिता सूक्ष्मा सूक्ष्मबुद्धिप्रबोधिनी षट्कोणा च त्रिकोणा च त्रिनेत्रा त्रिपुरसुन्दरी वृषप्रिया वृषारूढा महिषासुरघातिनी शुम्भदर्पहरा दीप्ता दीप्तपावकसन्निभा कपालभूषणाकाली कपाला, कपाला माल्यधारिणी कपालकुण्डला दीर्घा शिवदूतीघनध्वनिः सिद्धिदा बुद्धिदा नित्या सत्यमार्गप्रबोधिनी कम्बूग्रीवावसुमती छत्रच्छाया कृतालया जगद्गर्भाकुण्डलिनि भुजङ्गाकारशायिनि प्रोल्लसत्सप्त पद्मा च नाभीनालमृडालिनि मूलाधारा निराकारा वह्निकुण्डलकृतालया वायुकुण्डसुखासीना निराधारा निराश्रया श्वासोच्छवासगतिर्जीवा ग्राहिणी वह्निसंश्रया वल्ली षडसा स्वादलोलुपा तपस्विनी तपःसिद्धि तपसाः सिद्धिदायिनी तपोनिष्ठा तपोयुक्ताः तापसी च तपःक्रिया सप्तधातुर्मयीर्मूर्तिः सप्तधात्वन्तराश्रया देहपुष्टिर्मनः पुष्टेर। अन्नपुष्टिर्बलोद्धता औषधी वेद्यमाता च द्रव्यशक्तिप्रभाविनी वेद्यावेद्यचिकित्सा च सुपथ्यारोगनाशिनी मृगया मृगमांसादा मृगत्वङ्गगलोचना वागुराबन्धरूपा च बन्धरूपा वधोत्तदा बन्दीबन्दिस्तुताकारा गारबन्धविमोचिनी शृङ्खलाकलहाबद्धा दृढबन्धविमोक्षिणि अम्बिकाम्बालिका चम्बा स्वच्छासाधुर्जनाचिता कौलिकीकुलविद्या च सुकूलाकुलपूजिता कालचक्रभ्रमा भ्रन्ता विभ्रमा ब्रह्मनाशिनि वाक्यालीमेघमाला च सुवृष्टिः सस्यवर्धिनी अकारा च इकारा च उकारौकाररूपिणि हिङ्कारबीजरूपा च क्लिङ्काराम्बरवासिनि सर्वाक्षरमयी शक्तेरक्षरावर्णमालिनि सिन्दूरारुणवर्णा च सिन्दूरतिलकप्रिया वश्या चावश्य बीजा च लोकवश्यविभाविनि नृपवश्या नृपैः सेव्या नृपवश्य करप्रिया महिषा नृपमान्या च नृपान्या नृपनन्दिनी नृपधर्ममयि द्रप धन्या धनधान्यविवर्धिनि चतुर्वर्णमयि मूर्तिश्चतुर्वर्णैश्च पूजिता सर्वधर्ममयि सिद्धिश्चतुराश्रमवासिनि ब्राह्मणी क्षत्रिया वैश्या शुद्रा वरवर्णजा वेदमार्गरता यज्ञा वेदेर्विश्वविभाविनि अनुशस्त्रमयी विद्या वरशस्त्रास्त्रधारिणि सुमेधा सत्यमेधा च भद्रकाल्यः पराजिता गायत्री सत्कृतेः सन्ध्या सावित्री त्रिपदाश्रयां त्रिसन्ध्या त्रिपदे धात्री सुपरवासामगायिनी बालिका बाला, बाला सनातनी गर्भाधारधरा शून्य गर्भाशयनिवासिनी सुरारिधातिनी कृत्या पूतना च तिलोत्तमा नन्दा भवानी बाबनाशिनी पटाम्बरधरा गीतेः सुगीतिर्ज्ञानगोचरा सप्तस्वरमयि तन्त्री षडजमध्या मधैवता मूर्च्छना मूर्छासुस्थानवासिनी अट्टाटहासिनी प्रेता प्रेतासननिवासिनि गीतनित्यप्रिया कामा तुष्टिदा पुष्टिदा क्षमा निष्ठासत्यप्रिया प्राज्ञा लोलाक्षी च सुरोत्तमा सविषा ज्वालिनी ज्वाला विश्वमोहातिनाशिनी शतमारी महादेवी वैष्णवी शतपत्रिका विषारिर्नागदमनि कुरुकुलया मृतोद्भवा भूतभीतिहरारक्षा भूतवेषविनाशिनी रक्षोग्नि राक्षसी रात्रिर्दीर्घनिद्रा निवारिणी चन्द्रिका चन्द्रिकाचन्द्रकान्तिश्च सूर्यकान्तिर्निषाचरी डाकिनी शाकिनी शिष्या हाकिनी चक्रवाकिनी शीता शीतप्रिया सकला वनदेवता गुरुरूपधरा गुर्वी महामारी महामारिविनिन्द्रा च तन्द्रामृत्युविनाशिनी चन्द्रमण्डलसङ्काशा चन्द्रमण्डलवासिनि अणिमादिगुणोपेता सुस्पृहा कामरूपिणी अष्टसिद्धिप्रदा प्रौढा दुष्टदानवघातिनि अनादिनिधना पुष्टिश्चतुर्बाहुश्चतुर्मुखी चतुस्समुद्रशयन चतुर्वर्गफलप्रदा काशपुष्पप्रतिकाशा श्रतकुमुदलोचना सोमसूर्याग्निनयना भ्रमविष्णुशिर्वार्चिता कल्याणीकमला कन्या शुभामङ्गलचण्डिका भूता भव्या भविष्या च शैलजा शैलवासिनी वाममार्गरता वामा शिववामाङ्गवासिनी वामा वामाचारप्रिया तुष्टिर्लोपामुद्रा प्रबोधिनी भूतात्मा परमात्मा च भूतभावविभाविनी मङ्गला च सुशीला च परमार्थप्रबोधिनी दक्षिणा दक्षिणामूर्तेः सुदीक्षा च हरिप्रसोः योगिनी योगयुक्ता च योगाङ्गध्यानशालिनि योगपट्टधरा मुक्ता मुक्तानां परमागतिः नारसिंही सुजन्मा च त्रिवर्गफलदायिनी धर्मदा धनदा चैव कामदा मोक्षदाद्यतिः साक्षिणी क्षणदाकाङ्क्षा दक्षजाकूटरूपिणि ऋतुः कत्यायनि स्वच्छा कविप्रिया सत्यगमा बहिस्था च काव्यशक्तिः कवित्वदा मीनपुत्री सती साध्वी मैनाकभगिनी तडे सौदामिनि सुदामा च सुधामा धामशालिनि सुधा सौभग्यदायिनीजौश्च श्रीकृते श्रीकृतेवसना चैव कङ्कालिकलिनाशिनी रक्तबीजवधोद्युक्ता सुतन्तोर्बीजसन्ततिः जगज्जीवा जगद्बीजा जगतत्रयहितैषिणी चामीकररुचेश्चन्द्री साक्षाद्या षोडशीकला यत्तत्पदानुबन्धा च यक्षिणी धनदार्चिता चित्रिणी चित्रमाया च विचित्रा भुवनेश्वरी चामुण्डामुण्डहस्ता च कण्डमुण्डवधोद्यता अष्टम्येकादशी पूर्णा नवमी च चतुर्दशी उमाकलशहस्ता च पूर्णकुम्भपयोधरा अभेरुर्भैरवी भैरु भीमा त्रिपुरभैरवी महाचण्डी च रौद्री च महाभैरवपूजिता हस्तिनी चण्डा कराला विकराला च घुरा घुर्घुरनादिनी दन्तोर्ध्वकेशी च कादम्बिनी विपाशा च काश्मीरीकुङ्कुमप्रिया कान्तिर्बहुसुवर्णा च रतेर्बहु सुवर्णदा रतेर मातङ्गिनीवरारोहा मत्तमातङ्गगामिनी हंसा हंसगतिर्हंसे हंसोज्ज्वलशिरोरुहा गुणचन्द्रमुखे श्यामा स्मितास्या च सुकुण्डला महिषी च सुलेखा लेखकप्रिया शङ्खिनी शङ्घहस्ता च जलदेवता कुरुक्षत्रावनीः काशी मथुरा कञ्चवन्तिका का तीर्था तीर्थकरप्रिया त्रिपुष्क प्रमे चोशस्थाकोशवासी कौशिकी चुशावर्ता कौशाबी शोकवर्धि कोशदा पदकोशाक्षी कौसुमकुसुमिया तोतला चुलाकोटे कूटस्थकोटलाशा स्वयंभूषा स्वूपुण्यवर्धि तेजस्विनी सुा चलदा बलदाइनी महाकोशी महावार्ता बुद्धिः सदसदात्मिका महाग्रहरासौम्या विशोकाशोकनाशिनी सात्विकी सत्त्वसंस्था च राजसी च रजोवृता तामसी च तमोयुक्ता गुणत्रयविभाविनी अव्यक्ताव्यक्तरूपा च वेदविद्या च शम्भवी शङ्करा कल्पिनी कल्पा मनसङ्कल्पसन्ततिः शक्तिः सर्वश्रवणगोचरा सर्वज्ञानवतीवाच्छा सर्वतत्त्वावबोधिका जागृतिश्च सुषुप्तिश्च स्वप्नावस्था तुरीयका सत्वरा मन्दरा गतिर्मदिरामोददायिनी मानभूमिः पानपात्रा पानकरोद्यता आधूर्णारूणनेत्रा च किञ्चिदव्यक्तभाषिणी आशापुरा च दीक्षा च दक्षा दीक्षितपूजिता नागवल्ली नागकन्या भोगिनी भोगवल्लभा सर्वशास्त्रमयी विद्या सुस्मृतिर्धर्मवादिनी श्रुतिस्मृतिधराज्येष्ठा श्रेष्ठा पातालवासिनी मीमांसा तर्कविद्या च सुभक्तिर्भक्तवत्सला ना भाववर्जिता नागपाशधरा मूर्तिर्गाधा नागकुण्डला सुचक्राचक्र मध्यस्था चक्रकोणनिवासिनी सर्वमन्त्रमयि विद्या सर्वमन्त्राक्षरावलिः मधुस्त्रवास्त्रवन्ती च भ्रमरे भ्रमरालिका मातृमण्डलमध्यस्था मातृमण्डलवासिनी कुमारजननि क्रूरा सुमुखी ज्वरनाशिनी निधाना पञ्चभूतानां भवसागरतारिणी अक्रूरा च ग्रहावती विग्रहा ग्रहवर्जिता रोहिणी भूमिगर्मा च कालभूः कालवर्तिनी कलङ्करहितानारे चतुषष्ठयद्भिधावती अतीता विद्यमाना च भाविनी प्रीतिमञ्जरी सर्वसौख्यवति युक्ति प्राहारपरिणामिनि जीर्णा च जीर्णवस्त्रा च नूतना नववल्लभा अजरा च रजः प्रीता रतिरागविवर्धिनी पञ्चवातगतिर्भिन्ना पञ्चश्लेष्माशयाधरा पञ्चवित्तवतिः शक्तेः पञ्चस्थानविभाविनि उदक्त्या च भृश्रन्ते बहिप्रस्रविणी त्रया रजः शुक्रधराशक्तिर्जरायुर्गर्भधारिणि त्रिकालज्ञा त्रिलिङ्गा च त्रिमूर्तेस्त्रिपुरवासिनिरागाशिवतत्त्वाच कामतत्त्वानुरागिणि प्रावाचि प्रतीची च दिगुदीची च दिग्विदिग्दिशा अहङ्कृतेरहङ्कारा बाला माया बलिप्रिया शुकश्रवासामिधेनि श्रद्धा देवता माता मातामह तृप्ती पितु माता महे स्नुषा दौहणी पुत्री पौत्री नपत्री शिशुप्रििया स्तनदातनधारा च विश्वनीनी शिशत्संगधरा दोला लोला क्रीडाभिन उर्वशी कदलीके विशिखा शिखिवर्तिनी खटवांगधारिणी खड़ग बाणपुखावर्ति लक्ष्य प्राप्ति करा लक्ष्य लक्ष्य चुभ लक्षण वर्ति सुपथाचार परिघा चनेर्वुतु प्राकार वलया वेला मर्यादा च महोदधि पोषिणी शोषिणी शक्तिर्दीर्घकेशी सुलोमशा ललिता मंसला तन्वे वेद वेदंगधारिणी नरा शरमुंडस्थिभूषण अक्षक्रीडारे शारी शारिकिकाशुकी शंभरे गारुड़े विद्या वारुणी वरणाचिता वाराही तोहस्तावसुंधरा मीनमूर्तिर्धरा मूर्ते वदान्या प्रतिमाश्रया आमूर्ता चालिग्रामशिलाशुचि स्मृति संस्कार चुसंस्कारा संस्कृति च गाथा गीतिः प्रहेलिका इडा च पिङ्गलापिङ्गा सुषुम्ना सूर्यवाहिनी शशीस्रवा च तूलास्था काङ्किल्यमृतजीविनी अणुरूपा बृहद्रूपा लघुरूपा गुरुस्थिता स्थावराजङ्गमा चैव वित्तकर्माफलप्रदा विषयाक्रन्तदेहा च निर्विशेषा जितेन्द्रिया चितस्वरूपा चिदानन्दा परब्रह्मप्रबोधिनी निर्विकारा च निर्वीरा विरति सत्यवर्धि पुरुषाग्या चिन्ना चाते कवल्ययिनी विविक्तसेविनी प्रज्ञा जनयत्री च बहुश्रुतिहामस्तका सर्वोकसेवी शिवा शिव प्रिया सेव्या सेवाफलवर्धि कलौकल के प्रिया काल दुष्टम्छ विनाशिनी प्रत्यंचा चनुर्यट्टे खड़गधारा दुरा रते अश्वृति वलगा च त्रिणी सेन्मृतुवाणी वीरभूर्वीरमाता वीरसूरवीरन जय श्रीर जय दीक्षा चयधाजय वर्धि सौभाग्य सुभगाकारा सर्वौभाग्यवर्धि क्षेमंक क्षेमू सत्कीर्ति पथिदेवतायी मूर्व मयि प्रभासी सिद्धि प्रदाशक्ति मंगल मंगला, मंगला। पुण्यसहस्रनामेदं शिवायाः शिवभाषितम् इति श्रीरुद्रयामलतन्त्रे भवानी नाम सहस्रस्तोत्रम् सम्पूर्णम्